यत् शब्द पुल्लिंग प्रथमा यह यौ ये द्वितीया यम यौ यान तृतीया येन याभ्याम यहि चतुर्थी अस्मै याभ्याम एभ्यः पंचमी यस्मात् याभ्याम एभ्यः षष्ठी यस्य ययोः येषाम् सप्तमी यस्मिन् ययोः येषु प्रथमा यह यौ ये द्वितीया यम यौ यान तृतीया येन याभ्याम यहि चतुर्थी यस्मै याभ्याम एभ्यः पंचमी यस्मात् याभ्याम एभ्यः षष्ठी यस्य ययोः येषाम् सप्तमी यस्मिन् ययोः येषु प्रथमा यह यौ ये द्वितीया यम यौ यान तृतीया येन याभ्याम यहि चतुर्थी यस्मै याभ्याम एभ्यः पंचमी यस्मात् याभ्याम एभ्यः षष्ठी यस्य ययोः येषाम् सप्तमी यस्मिन् ययोः येषु यह यौ ये यम यौ यान येन याभ्याम यहि यस्मै याभ्याम एभ्यः यस्मात् आभ्याम एभ्यः यस्य ययोः येषाम् यस्मिन् ययोः येषु।